नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य अष्टम कथायाः विषये आलोचनां करिष्यामः। एतस्याः अष्टमकथायाः शीर्षकस्य नाम भवति जीवितकला इति। तर्हि इदानीम् आरम्भं कुर्मः। एकदा एकः 12 शृङ्गपशुः नद्यां जलमपिबत्। जलपानावसरे जले स्वप्रतिबिम्बं दृष्ट्वा गद्गदोऽभूत् तथा प्रभुं धन्यवादं प्रदाय अवोचत्, भोः प्रभो तव महिमा अपारः। त्वं मम शरीरं सुन्दररूपेण निर्मितवान् असि, किन्तु यदा 12 शृङ्गस्य दृष्टिः स्वपादयोः पतिता तदा प्रभौ दोषारोपं कृत्वा अवदत्, भोः प्रभो त्वं मम पादद्वयं कृशं तथा लघु किमर्थं कारितवान्। जलपानात् परं यदा अरण्याभिमुखी आसीत् 12 शृङ्गपशुः तदा तस्य दृष्टिः एकस्य सिंहस्योपरि पतिता। सिंहं दृष्ट्वा स्वजीवनरक्षणार्थं शीघ्रेण 12 शृङ्गाः अधावत्। तथा यथा कथञ्चित् सिंहाद् विमुक्तः अभूत्। 12 शृङ्गाः क्रन्दित्वा अवदत्, यदि ईश्वरः मम पादद्वन्द्वं बृहत् तथा स्थूलमकरिष्यत् तर्हि अहम् एतावता वेगेन धावितुं नाशक्यम् इति। यदा 12 शृङ्गाः मुक्तप्राङ्गणमतिक्रम्य एकस्मिन् घनारण्ये प्राविशत् तदा हठादेव एकः चित्रकव्याघ्रः तमेव आक्रमत्। 12 शृङ्गाः स्वप्राणरक्षार्थम् अधावत्, किन्तु स्वजीवनं रक्षितुं नैव समर्थोऽभूत्। कारणं यदा 12 शृङ्गाः धावन्नासीत् तदा तस्य शृङ्गः अरण्यलताभिः आबद्धः आसीत्। अतः सः धावितुं न शशाक। अन्तिमे चित्रकव्याघ्रः तस्याक्रमणम् अकरोत्। आसन्नमृत्युकाले सः 12 शृङ्गपशुः एकां शिक्षणीयकथाम् अवदत्। ययोः पादयोः विषये अहं भगवन्तं दोषारोपम्
अकरवम् आसम् ताभ्यां पादाभ्यां स्वप्राणान् रक्षितवान् येषां शृङ्गाणां विषये कदापि प्रभुं नैव अनिन्दं दोषारोपं च नैव अकरवं तेनाहम् अद्य मृत्युमाप्नोमि अस्मात् जीवितकला शिक्षणीया शिक्षा कदापि कस्यापि निंदा न कर्तव्या अद्य एतावत्पर्यन्तं लघुकथाकाव्यस्य अष्टमकथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः नवमकथायाः विषये आलोचनां करिष्यामः। धन्यवादाः। नमो नमः।